वयं ब्राह्मणाः अजं कुक्कुरं वदामः, वयम् अजं चोरयामः। किमस्तु? आम् आम् अस्तु तथैव। हे ब्राह्मण, किमर्थं कुक्कुरमानयति? एषः अजः न कुक्कुर। न पश्यसि, एषः अजः कुक्कुर न। हे ब्राह्मणः, हरि ओम्। हे ब्राह्मणः, त्वम् अपराधं करोषि, त्वं दोषं करोषि, त्वं पापं करोषि। अहं वा अपराधं वा दोषं वा त्वं न पश्यसि। हे ब्राह्मणः, त्वं पापं करोषि, त्वं कुक्कुरमानयसि। एषः अजः। न एषः कुक्कुर न। हरि ओम्। हे ब्राह्मण, त्वं पापं करोषि, त्वं दोषं करोषि, त्वम् अपराधं करोषि। अहम् अपराधं न करोषि। न त्वम् अपराधं करोषि। एषः कुक्कुर। त्वं न पश्यसि, एषः अजः कुक्कुर न। हे ब्राह्मण, त्वं न पश्यसि, एषः कुक्कुर अजः नास्ति। एषः अजः, एषः कुक्कुर अस्ति, एषः कुक्कुर। एवं वा सत्यं वा? प्रथमः, द्वितीयः, तृतीयः सर्वे कुशलः। कुक्कुरः वदति, अजः न वदति। एषः कुक्कुर अस्ति, अजः नास्ति। चोरः वञ्चकः असत्यम् अवदन्, ब्राह्मणः वञ्चयित्वा अजम् अनयन्। अतः किं सत्यं किम् असत्यं, कः धर्मः अधर्मः चिन्तयामः। धन्यवादः।